योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, भगवन्तः रसराजप्रभवः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारं चैत्रमासे कृष्णपक्षे द्वितीयायां भौमवासरे एतदनुसारम् एप्रिल् मासस्य 15 दिनाङ्के 25-उत्तर-2000तमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा पुनरेकवारं वयं मङ्गलाचरणपुरस्सरं विवेकचूडामणिं प्रविशामः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। इदानीम् अस्माभिः ध्यानसाधना प्रकरणस्य का फलश्रुतिः तस्मिन् विषये अत्र भगवत्पादैः 3 श्लोकाः प्रतिपादिताः सन्ति। तेषां श्लोकानां वयम् आश्रयं कुर्मः। स्वबोधमात्रं परिशुद्धतत्त्वं विज्ञाय संघे नृपवच्च सैन्ये तदाश्रयस्वात्मनि सर्वदा स्थितो विलापय ब्रह्मणि विश्वजातम् इति एकः श्लोकः अत्र भगवत्पादाः कथयन्ति। यथा कश्चित् एकः राजा भवति एवं च स राजा सर्वदा सुरक्षितः भवति, कारणं तस्य सैन्यं नृपस्य राज्ञः रक्षणाय एव कार्यं करोति। एवं च सैन्यस्य बलेन राजा अपि स्फूर्तिवान् भवति। सः नैष्ठिकः राजा तस्य सैन्यबलेन सुरक्षितः भवति। एवं च सैन्यमपि स्वकीयं कार्यं करोति, राजा अपि तथैव करोति। अत्र राजा निष्क्रियः अस्ति, अर्थात
एकामपि क्रियां न करोति, क्रियारहितः इति निष्क्रियः। तथापि जड़ पदार्थेषु चेतन पदार्थेषु राज्ञा एव चैतन्यं प्रदीयते। सैन्यस्य मध्यभागे स्थित्वा अयं राजा चैतन्य प्रदानात्मकं कर्म करोति, अर्थात चैतन्यं प्रददाति। चैतन्य प्रदानात्मकं कर्म करोति नाम चैतन्यं प्रददाति। तर्हि अत्र राजा अर्थात कः, सैन्यम् अर्थात किं? तर्हि किञ्चिदस्माभिः ह्यस्तनदिवसे ज्ञातम्। तर्हि अत्र राजा नाम आत्मा, एवं च सैन्यं नाम शरीरे पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि, पंच तन्मात्राणि, पंच महाभूतानि, अंतःकरण चतुष्टयम्, एतत् सर्वमपि तस्य नृपस्य सैन्यं वर्तते। तत्र च अयं राजा सुरक्षितोऽस्ति। अतः एतस्य कस्यापि राज्यस्य ज्ञानं प्राप्तव्यमस्ति चेत् नृपेण किं क्रियते तद् ज्ञेयं भवति। सैन्यं किं करोति तद् ज्ञेयं नास्ति। तद्वद् अस्माकं शरीरेपि कः ज्ञेयः? तर्हि एकः आत्मा अस्ति, सः ज्ञेयः। ज्ञेयः अर्थात ज्ञातुं योग्यः ज्ञेयः। आत्मा ज्ञेयः अस्ति। यथा एतस्य संपूर्णस्य जगतः आत्मा सूर्यः अस्ति, तद्वत् अस्माकं शरीरस्यापि एकः सूर्यः भवति। रुद्राष्ट्राध्याय्यां चतुर्थे अध्याये अंतिमे मंत्रे एतदागच्छति। आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन्। तर्हि अत्र अयम् आत्मा ज्ञेयः अस्ति। अस्माकं जीवनस्य परमं चरमं लक्ष्यम् इदमेव अस्ति यत् अयम् आत्मा ज्ञेयः। यथा चतुर्षु महावाक्येषु अपि एकमस्ति, अयमात्मा ब्रह्म। तर्हि ब्रह्मभूतस्य आत्मनः एव ज्ञानम् इति मानवजीवनस्य सार्थक्यं प्रतिपादयति। तर्हि अनेन ध्यानसाधना प्रकरणेन इदमपि एकं कार्यं भविष्यति। तद्वत् तृतीये एवं च अन्तिमे श्लोके फलश्रुति रूपेण पुनः कथयति बुद्धौ गुहायां सदसद्विलक्षणं ब्रह्मास्ति सत्यं परमद्वितीयं तदात्मना योऽत्र वसेद् गुहायां पुनर्न तस्यांगगुहा प्रवेशः। आदौ पदच्छेदः। बुद्धौ गुहायां सदसद्विलक्षणं ब्रह्म अस्ति सत्यं परम अद्वितीयं तद् आत्मना यः अत्र वसेत् गुहायां पुनः न तस्य अंगगुहा प्रवेशः इति पदच्छेदः। कीदृशः अयमात्मा? तर्हि उक्तं सदसद्विलक्षणः, अर्थात वैलक्षण्यम् अस्ति आत्मनः। श्रीमद्भागवत महापुराणेपि
आत्मनः स्वरूपं बहु उत्तमतया प्रतिपादितं वर्तते। द्वितीयस्कन्धे अपि आगच्छति, सप्तमस्कन्धे अपि आगच्छति, एकादशस्कन्धे अपि आगच्छति आत्मनः स्वरूपं। तर्हि आत्मज्ञानं नाम आत्मविषयकं ज्ञानं। तर्हि अत्र अस्माभिः इदं ज्ञेयमस्ति यत् अयम् आत्मा अद्वितीयः अस्ति। अद्वितीयः नाम न द्वितीयः इति अद्वितीयः। किन्तु अत्र उक्तं बुद्धौ गुहायां। बुद्धौ इति बुद्धिशब्दस्य सप्तमी एकवचनं वर्तते। गुहायाम् इति गुहाशब्दस्य सप्तमी एकवचनम् अस्ति। बुद्धिरूपायाः गुहायाः अन्तः आभ्यन्तरजगति यः तिष्ठति सः आत्मा। तर्हि एकवारं बुद्धिरूपायाः गुहायाः तत्र यः विराजते, यः तिष्ठति, यः निवसति, यत्र विद्यमान अस्ति सः आत्मा, तत्र ब्रह्मरूपेणैव एतस्य आत्मनः स्थितिः वर्तते। ब्रह्मा अस्ति, अयम् आत्मा ब्रह्मा अस्ति अर्थात ब्रह्म अस्ति। तर्हि कदाचित् प्रश्नः भवति, अयम् आत्मा एव ब्रह्म अस्ति चेत् तस्य स्थाने अर्थात आत्मनः स्थाने अस्माभिः ब्रह्मशब्दस्य एव वारं वारं प्रयोगः कर्तव्यः, येन अयम् एकः विचारः दृढः भवेत् यत् यस्य ब्रह्मणः शोधने अहम् अस्मि, अन्वेषणम् अहं करोमि, तद् ब्रह्म अर्थात् अयम् आत्मा। तर्हि अत्र भगवत्पादैः तदेव प्रोक्तं। किं? तर्हि अत्र विशेषणानि प्रदत्तानि सन्ति आत्मनः। तत्र एकं विशेषणं प्रदत्तम्, अत्र ब्रह्मणः इत्यस्य विशेषणानि सन्ति इति कृत्वा नपुंसकलिङ्गे तानि विशेषणानि सन्ति। किन्तु सर्वाण्यपि विशेषणानि आत्मनः वर्तन्ते। किन्तु आत्मने ब्रह्मशब्दः प्रयुक्तः इति कृत्वा नपुंसकलिङ्गे तानि विशेषणानि सन्ति। सदसद्विलक्षणं ब्रह्मतत्त्वं कीदृशमस्ति? सदसद्विलक्षणं। सदसद्विलक्षणं नाम आत्मानात्मतत्त्वयोः विशिष्टं ज्ञानं धारयितुं क्षमता यस्य अस्ति। आत्मतत्त्वम् अनात्मतत्त्वम् अर्थात सदसद्विलक्षणम्। नित्यानित्यवस्तु विवेकः। यदि कश्चित् पृच्छति विवेकशब्दस्य अर्थः कः भवति, तर्हि शास्त्रस्य एकं कार्यमस्ति विवेकस्य जागरणम्। यथा श्रीमद्भागवत महापुराणे माहात्म्ये प्रथमः एव प्रश्नः पृष्टः, भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवैः क्रियते कथम्। तर्हि प्रथमः प्रश्नः अस्ति विवेकवृद्धिः कथं भवेत्। तर्हि पुनः तत्रैव प्रश्नः भवति यद् विवेकस्य जागरणं तु पृष्टं, किन्तु विवेकः अर्थात् कः विवेकः? पुनश्च तत्रैव महात्म्ये उक्तं भाग्योदयेन बहुजन्म समर्जितेन सत्संगमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकार नाशं विधाय हि तदोदयते विवेकः, तदा विवेकः उदयते। पुनः तत्र बहूनि कारणानि प्रदत्तानि सन्ति। यदनेन कारणेन विवेकस्य जागृतिः भवेत्, अनेन कारणेन विवेकः जागृतः भवेत्। किन्तु विवेकशब्दस्य अर्थः कः?
शास्त्र परंपरायां विवेक शब्दस्य अर्थः कः भवति? एकः शब्दः अस्ति विनयः, एकः शब्दः अस्ति विवेकः। श्रीमद् भागवत महापुराणे तदर्थं तृतीयः शब्दः प्रदत्तः वर्तते प्रश्रयः। प्रश्रयः अर्थात् विवेकः। किन्तु विवेक शब्दस्य अर्थः कः? अस्माकं गृहे कश्चित् अभ्यागतः, कश्चित् अतिथिः आगच्छति चेत् अस्माभिः जलं गृहीत्वा एकस्मिन् पात्रे सम्यक् प्रकारेण बहु विनयपूर्वकं तत् जलं तस्मै प्रदीयते, स्वागतं स्वागतमिति कथ्यते। भोजनस्य समयः अस्ति चेत् भोजनाय निमन्त्रणं दीयते। एवं च यदि एवं प्रकारेण व्यवहारः क्रियते चेत् अस्माभिः विचार्यते अयम् एकः विवेकः। यथा गुरुं दृष्ट्वा छात्रः प्रणमति, कश्चित् विचारयति अयं छात्रः विवेकसम्पन्नः अस्ति। समये वर्गं प्रविशति, सम्यक् प्रकारेण पठति, गुरोः आज्ञायां तिष्ठति। तद्वत् गृहेपि बालकः सम्यक् प्रकारेण कार्यं करोति, मातुः पितुः आज्ञां पालयति। अस्माभिः विचार्यते अयं बालः विवेकसम्पन्नः अस्ति, अयं विवेकः। स विवेकः सत्यं, किन्तु तदर्थं शब्दः अस्ति विनयः। विनयी अस्ति इति वक्तुं शक्यते, किन्तु विवेक शब्दस्य अर्थः भवति नित्यानित्यवस्तु विवेकः। एतादृशी व्याख्या प्रदत्ता वर्तते। किं नित्यं किम् अनित्यम् इत्यस्य ज्ञानम् अर्थात् विवेकः। किं सत्यं किम् असत्यम् इत्यस्य ज्ञानम् अर्थात् विवेकः। कुत्र मम हितं कुत्र अहितम् इत्यस्य विचारः अर्थात् विवेकः। किं सत्यं किम् असत्यम् इत्यस्य ज्ञानम् अर्थात् विवेकः। तर्हि नित्यानित्यवस्तु विवेकः। एतादृशस्य विवेकस्य पूर्णं ज्ञानम् आत्मनि वर्तते। आत्मा जानाति, अतः सः विवेकसम्पन्नः, अर्थात् नित्यानित्यवस्तु विवेकः तस्मिन् वर्तते। कश्चित् विद्यालयं गत्वा पठति, कश्चित् कदापि विद्यालयं न गच्छति, तथापि विवेकस्तु सर्वेषु वर्तते। सर्वेपि जनाः जानन्ति यद् विवेकः अर्थात् किम्। कुत्र मम कल्याणं कुत्र कल्याणं नास्ति, कुत्र मम श्रेयः कुत्र मम प्रेयः, एतत् सर्वेपि जानन्ति। केवलं शास्त्राणि पठन्ति, संस्कृत विश्वविद्यालयेषु पठन्ति ते एव जानन्ति इति न, सर्वेपि जानन्ति। विवेकः परमात्मना सर्वेषु स्थापितः। किं पेयं किं न पेयं, किं भक्ष्यं किं न भक्ष्यं, कुत्र गन्तव्यं कुत्र न गन्तव्यम्, एतत् सर्वं विवेके आगच्छति। यः शास्त्राणि न पठति सोऽपि जानाति यद् ईश्वरः अस्ति, तथापि केचन जनाः तथा व्यवहरन्ति यद् ईश्वरः नास्ति, अतः ते नास्तिकाः। नास्ति भगवती बुद्धिः तेषाम् इति ते नास्तिकाः। किन्तु अन्तश्चेतसि रवः आगच्छति, ध्वनिः भवति यद् ईश्वरः अस्ति। तर्हि नित्यानित्यवस्तुनः विवेकः यस्मिन् वर्तते तद् ब्रह्म स आत्मा इति एकम् उक्तम्। एतस्य आत्मनः एतस्य ब्रह्मणः यदि नित्यं ज्ञानं भवति, सर्वासु अवस्थासु इदं ज्ञानं भवति चेदत्र भगवत्पादैः उक्तम् अंगगुहा प्रवेशः तस्य न भवति, अर्थात् पुनः मातुः गर्भं सः न प्रविशति। अत्र कीदृशः शब्दप्रयोगः कृतः?
अंगगुहा प्रवेशः अंगरूपस्य अत्र मातुः गर्भः एकः उक्तः अर्थात् पुनरपि जननं पुनरपि मरणम् इति न भवति सः मुक्तः भवति यथा मदालसा कथयति तद्वत् भवति मदालसा इति भारतीय परंपरायाः एका तादृशी नारी या नारी आत्मविश्वासपूर्वकं वदति यः कोऽपि जीवः एकवारं मम गर्भम् आगमिष्यति सः पुनः कदापि भूतले शरीरं धृत्वा नागमिष्यति कारणं तेन प्रकारेण अहं मम मातृत्वं प्रदास्यामि येन तस्य पुनर्जन्म न भविष्यति शुद्धोऽसि बुद्धोऽसि निरञ्जनोऽसि संसार माया परिवर्जितोऽसि संसार स्वप्नं त्यज मोह निद्रा मदालसा वाक्यमुवाच पुत्र तर्हि अत्र उक्तम् एतादृशस्य सदसद्विलक्षणस्य आत्मनः यद् आत्मतत्त्वमेव ब्रह्मतत्त्वं यद् ब्रह्मतत्त्वमेव सत्यं यद् ब्रह्मतत्त्वमेव परमं यद् ब्रह्मतत्त्वमेव अद्वितीयम् एतादृशं ज्ञानम् अर्थात् आत्मनः ब्रह्मणः एतानि विशेषणानि यत्र चिरं तिष्ठति एतानि विशेषणानि यत्र चिरं विराजमानानि सन्ति चिरं तिष्ठन्ति सः कदापि मातुः गर्भगुहां न प्रविशति तस्य प्रवेशः तत्र नास्ति अस्माभिः ज्ञातं श्रुतं च पूर्वं यत् विशेषतः त्रीणि कार्याणि सन्ति अध्यात्म ग्रंथस्य त्रीणि विशिष्टानि कार्याणि सन्ति प्रयोजनानि सन्ति एकं प्रयोजनमस्ति सदसद् वस्तु विवेकः द्वितीयं प्रयोजनमस्ति स्वानुभूतिः तृतीयं प्रयोजनमस्ति ब्रह्मणि स्थितिः तर्हि अस्माभिः किमर्थं शास्त्रं पठ्यते विवेकचूडामणिरिति एकः दार्शनिकग्रन्थः तर्हि यः कोऽपि दार्शनिकग्रन्थः वर्तते यः पारमार्थिकः ग्रन्थः अस्ति पुरुषार्थचतुष्टयं प्रतिपादयति तस्य ग्रन्थस्य वैशिष्ट्यत्रयं तर्हि सः ग्रन्थः दार्शनिकग्रन्थः एकं तु विवेकं जनयति स्वात्मानुभूतिं जनयति एवं च ब्रह्मणः नित्यज्ञानं नित्यस्थितिः अस्माकं चेतसि तद्ज्ञानं नैरन्तर्येण तिष्ठति एतत्त्रयं कार्यं वर्तते आध्यात्मिकग्रन्थस्य तर्हि यदि कश्चित् पृच्छति कः आध्यात्मिकग्रन्थः किं नाम शास्त्रं तर्हि किम् उत्तरं प्रदेयं विवेकस्य जागरणं करोति सः आध्यात्मिकग्रन्थः स्वानुभूतिं कारयति सः आध्यात्मिकग्रन्थः एवं च ब्रह्मणि अस्माकं स्थितिस्थापकतां च निरूपयति सः आध्यात्मिकग्रन्थः तर्हि एवं प्रकारेण वर्तमानकाले वयं सर्वेपि अंगगुहया बद्धाः वयं न जानीमः कति शरीराणि परिवर्त्य वयं समागताः किन्तु इतः परम् अग्रे अस्माकं शरीर परिवर्तनं न भवेत् तदर्थम् इयं यात्रा अस्माभिः कर्तव्या वर्तते शास्त्रेषु यः जीवः शरीरं धारयति तस्य स्थितिः कीदृशी भवति तद्वर्णनं
बहुषु स्थानेषु प्राप्यते। अंगम गलितं पलितं मुंडम दशन विहीनं जातं तुंडम वृद्धो याति गृहीत्वा दंडम तदपि न मुंचत्याशा पिंडम भज गोविंदम भज गोविंदम भज गोविंदम मूढ़मते प्राप्ते सन्निहिते मरणे नहि नहि रक्षति डुक्रुई करणे। तर्हि मानवदेहस्य या वृद्धावस्था वर्तते तस्याः वृद्धावस्थायाः वर्णनं बहुषु ग्रंथेषु कृतं वर्तते। तर्हि सा एका शारीरिकी पीडा वर्तते, आध्यात्मिकं दुःखम् इदम्। अर्थात सर्वप्रथमं दुःखं किम् इति यदा कश्चित् पृष्टवान् शास्त्रम् उद्दिश्य, हे शास्त्र, हे ग्रंथ, प्रथमं दुःखं किं भूतले भूम्यां पृथिव्यां प्रथमं दुःखं किं? तर्हि भवन्तः जानन्ति प्रथमं दुःखं किं? प्रथमं दुःखम् अस्ति जन्म ग्रहणं। जन्म दुःखम् इति उक्तं। जन्म दुःखम्, अस्माकं जन्म भवति इदमेव दुःखम्। पश्चादुक्तं जरा दुःखम्। यदा अस्माभिः जन्म गृह्यते पश्चात् कालक्रमेण जरा आगच्छति। जरा नाम वृद्धावस्था। का जरा इत्यस्य प्रश्नस्य यदि उत्तरं प्राप्तव्यम् अस्ति चेत् श्रीमद्भागवत महापुराणे चतुर्थस्कन्धे पुरञ्जनोपाख्याने जरायाः वर्णनमस्ति। जरा अर्थात् वृद्धावस्था। कीदृशी इयं वृद्धावस्था? किं किं भवति वृद्धावस्थायां? तर्हि यथा अत्र उक्तम् अंगं गलितं पलितं मुंडं दशनविहीनं जातं तुंडम्, एतत् सर्वं भवति वृद्धावस्थायाम्। अस्माकं जीवनम् अन्याश्रितं भवति, पराश्रितं भवति। इदमपि एकं दुःखं। किन्तु जरावस्था कदा आगच्छति? यदा जन्म गृह्यते, जन्म प्राप्यते। अतः शास्त्राणि कथयन्ति अत्र बहवः उपायाः दर्शिताः सन्ति। यदि तेषाम् उपायानां परिपालनं त्वया निष्ठया क्रियते चेत् तव जन्म एव न भविष्यति। जन्म न भविष्यति चेत् जरा नागमिष्यति। एवं च एतैर्दुःखैर् वा एतेभ्यः दुःखेभ्यः त्वं मुक्तः भविष्यसि। तर्हि किमर्थं जन्म मृत्योः चक्रात् मुक्तिर्भवेत् तस्मिन् विषये अस्माभिः विचारः न क्रियते। यदि तस्मिन् विषये विचारः क्रियते चेत् सार्थक्यं, सफलता। अत्र तदेव उक्तं यद् एतस्य विशुद्धचैतन्यस्य आत्मनः ब्रह्मणः ज्ञानम् एकवारं भवति। यद् ज्ञानं भवति तत् चिरकालं यावत् तिष्ठति चेत् पुनः तव मातुः गर्भे आगमनं न भविष्यति, नागमिष्यसि। त्वं नागमिष्यसि। कुत्र नागमिष्यसि? तर्हि गर्भपरिवर्तनं कृत्वा त्वं नागमिष्यसि। पुराकालेऽपि अस्माकं बहूनि जन्मानि जातानि स्युः। कस्यां योन्याम् इति वयं न जानीमः, किन्तु भवति इति सत्यम्। किं भवति? तर्हि विविधेषु मातृषु वा मातॄणां गर्भेषु अस्माकम् आवागमनं भवति। भगवत्पादैः तदेव कथितं पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम्। अत्र जननी नाम विविधासु योनिषु मातृरूपेण अस्माभिः यः गर्भः सम्प्राप्तः तस्मिन् गर्भे अस्माकं प्रवेशः भवति। कदाचित् मार्जारी रूपेण, कदाचित् वानरी रूपेण। एवं प्रकारेण विविधेषु गर्भेषु अस्माकं यात्रा भवति। किन्तु शास्त्राणि कथयन्ति मार्जारी रूपेण वा मार्जार रूपेण तव आगमनं मास्तु, वानर रूपेण तव आगमनं मास्तु, किन्तु मार्जारी भक्ति भवतु वानरी भक्ति भवतु इति द्विविधा भक्ति वर्तते। एका मार्जारी भक्ति भवति, एका वानरी भक्ति भवति।
तर्हि का मार्जारी भक्तिः का वानरी भक्तिः यदि संक्षेपेण कथनीयमस्ति चेत् ये ज्ञानिनः भवन्ति तेषां भक्तिः भवति वानरी भक्तिः, एवं च ये भक्ताः भवन्ति तेषां भक्तिः भवति मार्जारी भक्तिः। द्वयोः यदि सम्यक् प्रकारेण अवलोकनं क्रियते चेत् ज्ञातुं शक्यते। तर्हि एवं प्रकारेण अत्र उक्तम्, एकवारं ब्रह्मणः परिचयः भवति, ब्रह्मणः साक्षात्कारः भवति, ब्रह्मणः अनुभवः भवति, ब्रह्मणः प्रतीतिः भवति, पश्चात् एतत् सर्वं मिथ्या प्रतीयते। तदर्थम् अस्माकं प्रयत्नः अस्ति, तादृशः अस्माकं आग्रहः नास्ति यद् अनेन व्याख्यानेन अनेन श्लोकेन एव ब्रह्म साक्षात्कारः भविष्यति, किन्तु तदर्थं वयं प्रयत्नशीलाः, इदमेव अस्माकं सौभाग्यं। जगति बहवः जनाः विद्यमानाः सन्ति, किन्तु शास्त्रस्य एते त्रयः विषयाः सन्ति, विवेकजागरणं, स्वानुभूतिः, ब्रह्मणः अस्मासु स्थितिः इति त्रयः विषयाः सन्ति। ब्रह्म साक्षात्कारः इति अस्माकम् एकं परमं चरमं लक्ष्यम्। एतावत् ज्ञानं कति जनेषु वर्तते, एवं च तद्ज्ञानं प्राप्तुं कति प्रयत्नशीलाः सन्ति, तर्हि विरलाः सन्ति। अस्माकं तु इदं सौभाग्यं वर्तते यदद्य एतस्य विषयस्य चर्चा भवति, श्वः कदाचित् एतस्य विषयस्य अनुभूतिः भविष्यति, परश्वः कदाचित् सः विषयः अस्माकं चेतसि चिरं स्थास्यति। तर्हि अस्माभिः प्रयत्नस्तु कृतः, अनेन प्रयत्नेनैव। एवं च परमात्मा यदि अत्र प्रेरयति तस्यैव इदं तात्पर्यं वर्तते यद्वयम् एतस्य मार्गस्यैव यात्रिकाः स्मः, वयम् एतस्य मार्गस्य यात्रिकाः, तेन कारणेनैव परमात्मना अत्र वयं योजिताः। तर्हि अत्र पुनः उक्तं, यस्य सम्बन्धः ब्रह्मणा सह भवति, पश्चात् सः सर्वं स्वतः एव ज्ञातुं शक्नोति। कारणं तद् एकमेव ज्ञानं प्राप्तव्यम् अस्ति, ब्रह्म सत्यम् इति ज्ञानं प्राप्तव्यम् अस्ति। ज्ञानं तु वर्तते, सर्वेपि जानन्ति ईश्वरस्य सत्ता अस्ति, कर्तुम् अकर्तुम् अन्यथा कर्तुम् ईश्वरः अस्ति इति ये शास्त्राणि पठन्ति न पठन्ति ते सर्वेपि जानन्ति यत् सर्वं करोति ईश्वरः। विभुवरस्य लीलया अनुकम्पया अनुग्रहेणैव सर्वं भवति इति सर्वेपि जानन्ति, किन्तु तद्ज्ञानं चिरं न तिष्ठति। सर्वासु अवस्थासु तद्ज्ञानं चिरं तिष्ठेत्। तदर्थम् इयं यात्रा वर्तते। प्रतिदिनं किमर्थं प्रातः अयम् अभ्यासः? तर्हि एकमेव कार्यम्, एकमेव लक्ष्यं साधयितुं, किं कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः ईश्वरः। एतद् दृढं कर्तुमेव इदं ज्ञानम्, इयं यात्रा, इदं कथनम्, इदं व्याख्यानम्, अयं परिश्रमः, एतत् सर्वं तस्मात् कारणात् वर्तते। प्रतिदिनम् अस्माभिः एवं प्रकारेण विचार्यते प्रातः यद् ईश्वरः एव सर्वं करोति, तस्यैव सत्ता वर्तते, तस्य लीलया एव एतत् सर्वं जगत् चलति, एतत् जगत् चलति, स एव चालयति, कर्तुम् अकर्तुं स एव समर्थः अस्ति। जगतः उत्पत्तिं स्थितिं लयम् एतत् सर्वमपि स एव करोति। एतादृशं सर्वं दार्ढ्यं भवेत्, दृढता भवेत् अस्माकं चेतसि, तदर्थम् इयं यात्रा वर्तते। तर्हि ईश्वरेण सह अस्माकं सम्बन्धः शाश्वतिकः भवेत्, शाश्वतिकः सम्बन्धः। ईश्वरस्य सम्बन्धः जीवात्मना सह वर्तते, किन्तु जीवात्मनः सम्बन्धः ईश्वरेण सह अस्ति वा नास्ति? नास्ति चेत् कर्तव्यः। अस्माकं श्वासाः चलन्ति, तेनैव कारणेन वक्तुं शक्यते यद् ईश्वरेण अस्माभिः सह सम्पर्कः स्थापितः। यदा ईश्वरस्य सम्पर्कः पूर्णः भवति,
चेदेतस्मात् शरीरात् आत्मतत्त्वं निर्गच्छति। किन्तु वयं जागृताः वा सुप्ताः, वयं विचारमग्नाः वा ध्यानमग्नाः, श्वासाः चलन्ति तस्य तात्पर्यं यत् ईश्वरः अस्मासु स्निह्यति, ईश्वरस्य सम्बन्धः अस्माभिः सह वर्तते। किन्तु जीवात्मा परमात्मना सह बद्धः अस्ति वा न, जीवात्मनः परमात्मनि विश्वासः अस्ति वा न, तदेव एकं कार्यम् अस्माभिः कर्तव्यमस्ति। नान्यथा परमात्मा तु परमात्मनः सम्बन्धः वर्तते जीवात्मना सह, किन्तु जीवात्मनः अपि सम्बन्धः सम्पर्कः भवेत् परमात्मना सह, तदर्थम् इयं यात्रा वर्तते। अस्माकं श्वासाः चलन्ति, इदमेव प्रमाणं यद् ईश्वरः स्निह्यति, ईश्वरः जीवात्मनि स्निह्यति इति तदेव तस्य प्रमाणम्। तर्हि अस्माकं सम्पर्कः तेन सह भवतु, प्रतिक्षणं भवतु, अयं विश्वासः दृढः भवतु। पश्चात् जन्मनः अपि प्रश्नः नास्ति, मृत्योः अपि प्रश्नः नास्ति। कारणं यदि एकवारम् इदं ज्ञानं दृढं भविष्यति चेत् जन्म मृत्योः चक्रात् अर्थात् देहधारण विषये प्रश्नः एव न भविष्यति, शरीरस्य प्रश्नः एव नास्ति। तदर्थम् इयं यात्रा वर्तते। अतः त्रीणि अत्र प्रयोजनानि प्रदत्तानि, तानि प्रयोजनानि अस्माभिः स्थिरीकर्तव्यानि सन्ति। इदमेव कथनं वर्तते। एतादृशस्य ब्रह्मणः परिचयः अस्माभिः प्राप्तव्यः वर्तते, न केवलं प्राप्तव्यः अपितु दृढः कर्तव्यः। तदर्थम् इयं यात्रा। अस्तु, कालः सञ्जातः इति कृत्वा अयं विषयः नाम फलश्रुतिरूपस्य विषयस्य अत्र परिसमाप्तिः भवति। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।